अद्य संस्कृतभारत्याः सप्तमः लघुचलच्चित्रमहोत्सवः सम्पन्नः जातः। स्थलम् अस्ति उज्जयिनीं। महाकालस्य नगर्यां सम्पूर्णदेशतः ये पुरस्कृताः ते जनाः एकत्रिताः अभवन्। सामाजिकाः अपि स्थानीयाः कार्यक्रमे सम्मिलिताः अभवन्। मार्गदर्शकरूपेण त्रयः परीक्षकाः अपि अत्र समागताः आसन्। द्वौ मुम्बईतः, एकः भोपाल्तः इति। अत्र प्रतियोगितायां 90 चलचित्राणि आगतानि। तेषु 50 लघुचलचित्राणि, पुनः 30 रील्स् इति आहत्य जनानाम् उत्साहः उत्तमः आसीत्। तत्र सर्वविधपरीक्षणानि जातानि, पुरस्काराः घोषिताः। अस्तेयम् इति चलचित्रस्य द्वितीयः क्रमाङ्कः आगतः। अतः चलचित्रं 75,000 रूप्यकाणि प्राप्तवान्। सर्वेषां कलाकाराणां, मार्गदर्शकानां, निर्देशकानां च अभिनन्दनम्। अग्रे अपि ते सोत्साहेन अस्यां प्रतियोगितायां भागं स्वीकुर्वन्तु इति निवेदनम्। सर्वे उत्साहिनः प्रतिवर्षं भिन्नभिन्नकार्याणि कृत्वा संस्कृतस्य वर्धापनं कुर्वन्ति। अतः एतेषां समर्थनं, सहयोगः, प्रोत्साहनं च करणीयम्। एकदन्त इति तेषां वाहिनी वर्तते। तत्र ते सक्रियाः सन्ति, संस्कृतं निःशुल्कं पाठयन्ति। अतः ते अभिनन्दनीयाः।